श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। श्रीभगवान् उवाच त्रिविधा भवति श्रद्धाः देहिनां स स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्ध स एव सः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। शास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। कर्षयन्तः शरीरस्थं भूतग्रामचेतसः मां चैवान्तशरीरस्थं तान् विद्यासुर निश्चयान्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। आयुः सत्त्वबलारोग्य सुखप्रीति विवर्धनाः स्यासिन्धिता स्थिरा हृद्याः आहारा सात्विकप्रियाः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। त्वं बललवणत्युष्णः तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। यातयामं गतरसं भूतिपर्युषितं च यत् उच्छिष्टमपि चापेध्यं भोजनं तामसप्रियम्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। फलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यष्टव्यमेति मनः समादाय स सात्विकः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। अभिसन्धाय तु फलम् दम्भार्तामपि चैव यत् युज्यते भरतश्रेष्ठः तं यज्ञं विद्धि राजसम्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। विधिहीनमसृष्टान्नं मन्त्रहीनम् अदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। देव द्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शरीरं तप उच्यते। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायम् अभ्यसनं चैव वाङ्मयं तप उच्यते। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। मनः प्रसाद सौम्यत्वं मौनम् आत्मविनिग्रहः भावसंशुचिरित्येतत् तपो मानसमुच्यते। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। सत्कारमानपूजार्थं तपोदम्बेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा।
मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परसयोत्साधनार्थं वा तत्तामसमुदाहृतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिकिल्बिष्टं तद्दानं राजसंस्मृतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असकृतम् अवज्ञातं तत्ताम स्वमुदाहृतम् ॐ ह्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिताः पुरा ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा तस्मात् ॐ इत्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा सदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा सद्भावे साधुभावे च सदित्येतदु प्रयुज्यते प्रशस्ते कर्मणि तथा सच्शब्दः पार्थयुज्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यज्ञे तपसि दाने च स्थितिः सदीति चोच्यते कर्म चैव तदत्तीर्याम् सदित्येवाभिधीयते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा ॐ श्रीपरमात्मने नमः अथ अष्टादशोऽध्यायः अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वम् इच्छामि वेदितुं त्यागस्य च हृषीकेशः पृथक् केशिनिषूदन ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा श्रीं कृष्णाय गोविन्दाय पराक्रममन्त्रयं ब्रह्मदासहस्रवदनं जगन्नाथमोदय पुरन्नमाभनवदे महादुदर्शनाय धीत्रे ज्वालापरीराय सर्वदिक्षोणाराय ब्रह्मणे परञ्ज्योतिषे स्वाहा ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा ॐ मृत्यै नमः ॐ मृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मयायै नमः ॐ वादे नमः ॐ पद्मालयायै नमः ॐ पद्मालै नमः ॐ शुचये नमः ॐ स्वाहायै नमः ॐ सुधायै नमः ॐ सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मय्यै नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विधावर्यै नमः ॐ अदित्यै नमः ॐ दित्यै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ सुधारण्यै नमः ॐ कमलायै नमः ॐ कान्तायै नमः ॐ कामाक्षै नमः ॐ रघुनाथायै नमः ॐ अनुग्रहप्रदायै नमः ॐ बुद्धये नमः ॐ मनहायै नमः ॐ हरिवल्लभायै नमः ॐ शोकायै नमः ॐ मृदायै नमः ॐ दीप्तायै नमः ॐ लोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्मनाय नमः ॐ पद्माक्षे नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्माभ्रमायै नमः ॐ पद्ममुग्धे नमः ॐ पद्मनाभे
शुभप्रियायै नमः प्रभाले नमः पद्ममालाधराले नमः देव्यै नमः पद्मिन्यै नमः पद्मगन्धिन्यै नमः पुण्यगन्धाले नमः सुप्रसन्नाले नमः प्रसादाभिवृद्धये नमः प्रभाले नमः चन्द्रवदनाले नमः चन्द्राले नमः चन्द्रशकोदर्ये नमः चतुर्भुजाले नमः चन्द्ररूपाले नमः इन्दिराले नमः इन्दुशेखराले नमः आह्लादजनन्ये नमः पुष्ट्ये नमः शिवाले नमः शिवहर्ये नमः सत्ये नमः विमलाले नमः विश्वजनन्ये नमः दुष्टे नमः दारिद्र्यनाशन्ये नमः प्रियष्करण्ये नमः शान्ताले नमः शुक्लवाल्याम्बराले नमः श्रिये नमः भास्कर्ये नमः बिल्बलयाले नमः वरारोहाले नमः यशस्विन्ये नमः वसुन्धराले नमः मुराराङ्गाले नमः हरिण्ये नमः हरिणमालिन्ये नमः धनधान्यहर्ये नमः सिद्धये नमः श्रेष्ठज्ञाले नमः शुभप्रदाले नमः सर्वेश्वरानन्दाले नमः वरलक्ष्मी नमः वशप्रदाले नमः सुधारे नमः हिरण्यप्राकाराले नमः सुभद्रहृदयाले नमः दयाले नमः मङ्गलाले नमः देव्यै नमः विष्णुवस्थिताले नमः विष्णुपत्नी नमः मोहनाढ्ये नमः नारायणसमाश्रिताले नमः दारिद्र्यधुन्ये नमः देव्यै नमः सर्वरत्नालिन्ये नमः नवदुर्गायै नमः महाभाग्ये नमः ब्रह्मविष्णुशिवात्मिकाले नमः त्रिकालज्ञानसम्पन्नाले नमः भुवनेश्वर्यै नमः दुर्गाग्निरुद्रे दुर्बिन्ये त्रिगुणात्मिकायै श्रीलीलापरमेश्वर्यै नमः वन्दीदयां बृहद्गुरवे नमः लक्ष्मीनारायणाभ्यां नमः परिमलपत्रपुष्पाणि समर्पयामि सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति ततो जयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते तप्तते अग्नेन विधः सप्तजिह्वाः तप्तनिलय तप्तधामप्रियाणि तप्तहोत्राः तप्तधातारयन्ति सप्तयोनीनाभरणस्वाहा स्वाहा अग्नये सपरिवारेज्ञेश्वराय नमः देवतायै नमः सर्वाभ्यो देवताभ्यो नमः नारिकेलगन्धद्वयं गगनेफलानि निवेदयामि मध्ये मध्ये मधुरवाणीयं समर्पयामि अमृताभिधानमनीयं समर्पयामि भूर्भुवः स्वाहा पूगीफलताम्बूलं निवेदयामि ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः दर्शनाय विद्महे महाज्वालाय धीमहि तन्नः शक्रः प्रचोदयात् यतप्रचोदयोधानि नगेन्द्रधारगन्ने भान्दिकटोयमग्निः तमेव भाण्डमनभानि सर्वन्दस्य भारा सर्वमिदं बिभा सर्वोपचारार्थं दिव्यमङ्गलप्राप्त्यर्थं नमस्तापराधघ्रमार्थं दिव्यमङ्गलालङ्कारकर्पूरनीराजलदीपं सन्दर्शयामि हारमणीयं समर्पयामि रक्षां धारयामि ॐ हरायोगान् पुष्पं वेद पुष्पवान् प्रजावान् वरवान् भवति चन्द्रमावान् पुष्पं पुष्पवान् प्रजावान् वरवान् भवति यो वेदारवश्वरप्रोधो वेदान्तेन प्रतिष्ठितः सत्यप्रकृतिरीरत्ययः परश्वरहे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि नश्यन्ति प्रदक्षिणपदे पदे निकृष्टकामनाथाय प्रदक्षिणफलसिद्धये प्रदक्षिणं करोमि त्वां प्रसीद परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दनाभ्यो देवताभ्यो नमः वेदोक्तं पुष्पं समर्पयामि पुष्पं समर्पयामि छत्रचामराणि अनेकरोणि प्रदक्षिण प्रार्थनमस्काराः समर्पयामि यज्ञेनयज्ञमजन्तदेवाः तानि धर्माणि प्रधान्यासन्ने देहनाहं महिमानस्तुतन्ते यत्र पूर्वेधाभ्याः सन्ति देवाः अस्मात् कुम्भालेयेभ्यः मन्त्रेभ्यः
मध्यम् आपश्यम् धन्दमय